श्री गुरुचरणं श्रीमन्नारायणीयं दशका 4 वृत्तं रथोद्धता अष्टांगयोग तत्सिद्धिप्रकारः। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्णिमाप्नुयां ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कूर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत् आस्महे भवदुपासनोन्मुखाः अस्फुटे वपुषि ते प्रयत्नतो धारयेमधिषणा मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् ऊर्ध्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनः मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजसुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्ष्यपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मणार्द्गते ईयते भवतु पाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतः प्रलययेति मुक्तवां स्वेच्छया खलु पुरापि मच्युते संविभिद्य जगदण्डमोजसा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।